श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सौन्दर्यलहरी पंचम श्लोक। हरिस्त्वामाराध्य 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 प्रणतजनसौभाग्यजननीं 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 हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुरानारी भूत्वा पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् पुररिपुमपि क्षोभमनयत् पुररिपुमपि क्षोभमनयत् पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा स्मरोऽपि त्वां नत्वा स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा रतिनयनलेशेन वपुषा रतिनयनलेशेन वपुषा स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा स्मरोऽपि त्वां नत्वा रतिनयनलेशेन वपुषा स्मरोऽपि त्वां नत्वा रतिनयनलेशेन वपुषा मुनीनामप्यन्तः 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 प्रभवति हि मोहाय महताम् प्रभवति हि मोहाय महताम् प्रभवति हि मोहाय महताम् मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेशेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्।